होते हैं। अब वो कहाँ पर कितना वाटर सीप कर रहा है और उस हिसाब से फिर कहाँ पर लैंडस्लाइड हो जाएगा, इसका अनुमान लगाना थोड़ा कठिन है। इसलिए एक जो जनरल प्रिकॉशन है कि हर जगह जहां भी स्लोप है वहां पर थोड़ा एहतियात लेने की आवश्यकता है। बिल्कुल। और थोड़ा वेजिटेशन कवर जो है वो खत्म हो रहा है, उसके कारण भी ये लैंडस्लाइड की संभावनाएं बढ़ रही हैं, तो थोड़ा सा वेजिटेशन कवर को इम्प्रूव करने की जरूरत है। ठीक है। तो हम कोशिश करते हैं और सफल भी होते हैं कई जगह, लेकिन एक बहुत बड़े क्षेत्र में ये हो रहा है, इसलिए कभी कभी प्रिसीजन के साथ करना थोड़ा कठिन हो जाता है। बिल्कुल, निश्चित तौर पर, लेकिन मोटे तौर पर एक आइडिया या कहें एक समझ होती है, और जो हमारे वैज्ञानिक और विशेषज्ञ और स्थानीय एजेंसियां ये बता सकती हैं कि कौन सा इलाका खतरनाक है। और निश्चित तौर पर पेड़ों की उपस्थिति, जो पौधों का रोपण, वृक्षों की स्थिति, इस पे भी काफी कुछ निर्भर करता है। तो निश्चित तौर पर तैयारियां पूरी हैं। बहुत बहुत धन्यवाद। हमारे इस कार्यक्रम में इतना है। मैं धन्यवाद करना चाहूंगा डॉक्टर अजय कुमार नथानी साहब, आपका हमारे साथ जुड़ने के लिए। प्रोफेसर डॉक्टर सूर्य प्रकाश जी और कृष्णवत साहब, बहुत बहुत धन्यवाद हमारे साथ जुड़ने के लिए। तो निश्चित तौर पर यह समझना बेहद जरूरी है इस वक्त कि ये सिर्फ प्रकृति के माथे नहीं मढ़ा जा सकता। तमाम एजेंसियां और आम इंसानों की भी भूस्खलन में बड़ी भूमिका है कि विकास की गतिविधियां बिल्कुल वैज्ञानिक तरीके से हो। तो आपदा के सामना में आज इतना ही। नमस्कार। आप देख रहे हैं डीडी कश्मीर, एहसास कश्मीर का। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृति जैर्गुणैः। अयि भाषा कार्य निरताः भारतीय भाषा समुपासकाः, मातृभाषा प्रचारकाः, अध्येतारः च दूरदर्शन समाचार वाहिन्या प्रसार्यमाणे वार्तावली इत्येतस्मिन् संस्कृत भाषा कार्यक्रमे भवतः सर्वान् अभिनन्दामि। एषः अहं गवीश द्विवेदी। संस्कृत जगति प्रसिद्धे विशिष्टे च एतस्मिन् कार्यक्रमे अहं ऋचा अपि भवद्भ्यः सुधी दर्शकेभ्यः सप्रणामं स्वागतकर्म निभालयामि। साधु। कार्यक्रमस्य प्रस्तुति समये दर्शकानां स्वागतं तु नूनम् आवयोः आद्यं कर्म, अथ च प्रस्तुति माध्यमेन क्रमशः सूचना प्रदानमपि। आम्, अस्माकं शास्त्रेषु अपि कर्म विषये विवर्णितम् अस्ति। तत्र विशेषरूपेण श्रीमद्भगवद्गीतायां स्मृतिग्रन्थेषु च सविस्तरं कर्म विषये ज्ञातुं शक्नुमः। तर्हि कुतो विलम्बः? कर्म विषयकम् एव महाभारतीयं सुभाषितम् अद्य प्रस्तुमः दर्शकानाम् अभिज्ञानाय। शुभेन कर्मणा सौख्यम् दुःखं पापेन कर्मणा कृतं फलति सर्वत्र न कृतं भुज्यते क्वचित्। शुभ कर्म से सुख तथा पाप कर्म से दुख प्राप्त होता है। सर्वत्र कर्म ही फल देता है। बिना किए हुए कर्म का फल कहीं नहीं भोगा जाता।
Noble actions result in happiness. Ignoble actions fetch sorrow. Everywhere, it is actions that has consequences. Inaction never gives any result. सत्यम उद्यम पूर्वकं कृतैः कर्मभिः एव कार्यसिद्धिः भवति। अतः खलु सर्वः अपि कार्यनिरतः भवति एव। आम्, यथा अस्मदीयाः पत्रकार बान्धवाः सर्वदा वार्ता संकलन कार्ये संलग्नाः भवन्ति, तर्हि तेभ्यः कर्मफलं किं भवेत्? अलं चिन्तनेन। अधुना एव प्रवाहि वार्ताक्रमे तैः संकलिताः वार्ताः प्रस्तूय तान् अपि सन्तोषयामः, दर्शकानामपि ज्ञानं वर्धयामः। प्रधानमन्त्री नरेन्द्र मोदी शुक्रवासरे फिलीपीन्स देशीय राष्ट्रपतिना फर्डिनेण्ड मार्कोस जूनियर इत्येतेन सह मन्त्रणां कृतवान्। प्रोक्तवान् च यत् द्विपक्षीय सम्बन्धान् दृढयितुं सः फिलीपीन्स देशीय नेत्रा सह सम्मिल्य आचरितुम् उत्सुकः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी बुधवासरे अध्यन्तर्जाल माध्यमेन गुजरातस्य वलसाड जनपदे श्रीमद् राजचन्द्र मिशन धर्मपुर इत्येतत् सम्बद्धानां विभिन्नानां परियोजनानाम् उद्घाटनं शिलान्यासं च कृतवान्। पात्राचौल भ्रष्टाचार प्रकरणे प्रवर्तन निदेशालयेन निगडनानन्तरं शिवसेना दलस्य नेता सञ्जयः राउतः न्यायालय समक्षं प्रस्तुतः। न्यायालयेन च अभियुक्तस्य सञ्जय राउतस्य परिवीक्षणं मासस्य एतस्य 8 दिनाङ्कं यावत् वरिवर्धितम्। राष्ट्रिय मादकरोध्यभिकरणस्य राष्ट्रिय मादकान्वीक्षण प्रयोगशालायाः कार्यजातं सम्पूर्णतया वैधानिकं कारयितुं गतवर्षपरं राष्ट्रिय मादकरोध विधेयकं लोकसभायां राज्यसभायां च निर्विरोधरूपेण पारितीकृतमस्ति। साम्प्रतं संयुक्तराष्ट्रसम्बद्धः सन्धिः अपि एतस्मिन् प्रयुक्तः भविष्यति। संयुक्तराज्यामेरिकीय संसदः अध्यक्षायाः नैन्सी पेलोसी इत्येतस्याः ताइवान प्रवासानन्तरं बीजिंग वाशिंगटन इत्येतयोः मध्ये संघर्षस्थितिः वर्धिता अस्ति। चीनद्वारा संयुक्तराज्यामेरिकीयः राजदूतः एतस्मिन् विषये सविरोधं परिपृष्टः अस्ति। जगति घटितघटनाः द्रुतगत्या वीक्ष्य अधुना केन्द्रजप्रभागीये अग्रिमे चरणे अवलोकयामः वृत्तम्, यद्धि अस्ति राष्ट्रमण्डल क्रीडा विषयकम्। बर्मिंघम राष्ट्रमण्डल क्रीडासु भारतीय क्रीडकाः भव्यं प्रदर्शनं सन्ति कुर्वाणाः। यद्यपि राष्ट्रमण्डल क्रीडेतिहासः बहु प्राक्तनः एव, परं नवभारतस्य एते हि क्रीडकाः विश्वपटले स्वीय कौशलं विज्ञापयन्तः भारतीयां कीर्तिं प्रवर्धयन्तः दरीदृश्यन्ते। वर्तमाने तु भारतीय क्रीडकाः क्रीडा जगति तथाविधमपि कीर्तिमत्वं स्थापयन्ति यत् पूर्वत्र अस्माभिः न एव दरीदृष्टम् आसीत्। अत्र हि नीरज चोपड़ा द्वारा टोकियो ओलम्पिक्स इत्यत्र स्वर्ण पदक लब्धि भवेत् आहोस्वित् भारतीय बैडमिंटन दलीया थॉमस कप इत्येतस्याः विजयगाथा। प्रायः एतादृशी एव विजयगाथा एतस्यां राष्ट्रमण्डल क्रीडायाम् अपि दृष्टिपथे आगम्यमाना अस्ति। अतएव प्रायः 92 वर्षान्तरालात् परम् एतस्यां राष्ट्रमण्डल क्रीडायां तु भारतीय दलेन तासु एव क्रीडासु पदकानि अर्ज्यन्ते यत्र भारतीय दलं न कदापि साफल्यं प्राप्नोत् इति। यथा भारते लॉन बॉल्स इत्येतस्याः क्रीडायाः इतिहासः अति प्राक्कालिकः एव, तथापि न कदापि वयं राष्ट्रमण्डल क्रीडासु किमपि पदकं जेतुम् अत्र सफलाः सिद्धाः। सत्यपि एवम् एतस्मिन् क्रमे भारतीयाभिः कौशलयुताभिः महिला क्रीडाभिः एतत् कृत्वा अपि सन्दर्शितम् एव। भारतीय महिलानां लॉन बॉल्स इत्येतस्याः क्रीडायाः दलेन दक्षिणाफ्रीका दलं पराजित्य स्वर्ण पदकं स्वायत्तीकृतम्। एतस्मिन् क्रीडावर्गे भारतीय पुरुष दलम् अपि पृष्ठे न अतिष्ठत्। भारतीय क्रीडकः तेजस्वीन शंकरः उच्चकूर्द क्रीडायां राष्ट्रमण्डल क्रीडा सम्बद्धं भारताय हि प्रथमं पदकं प्राप्तवान्।
अपरत्र लम्बकूर्द क्रीडायां भारताय प्रथम रजत पदक भाग मुरली श्रीशंकरः जातः। अथ यदि स्क्वैश इत्येतस्याः क्रीडायाः क्रियते चर्चा तदा तु एतस्मिन् क्रमे भारतेन अत्र अपि क्रीडाविशेषे पदकम् अर्जितम्। भारतस्य अनुभवी क्रीडकः सौरव घोषालः स्क्वैश क्रीडायां प्रथम पदकं प्राप्तवान्। अवधेयास्पदम् एतत् यत् भारतेन इतः प्राक् एतादृश क्रीडासु न एकमपि पदकं जितम् इति। भारत्तोलन क्रीडायाः यदि क्रियते चर्चा तदा तु गत प्रदर्शनम् इव एव अत्रापि भारतीय क्रीडकाः राष्ट्रमण्डल क्रीडायोजने स्वीयं वर्चस्वं यथा पूर्वं प्रदर्शयन्तः सन्ति। तावत् भारतेन भारोत्तोलन वर्गे स्वर्ण पदकत्रय समेतानि 10 पदकानि अधिगतानि सन्ति। मल्लयुद्ध क्रीडा वर्गे अपि भारतीय क्रीडक वर्चस्वं दरीदृश्यमानम् एव, यत्र बजरंग पूनिया, दीपक पूनिया, साक्षी मलिक इत्येतैः क्रीडकैः तु अधिकानुभविनः अपि मल्लयोद्धि क्रीडकाः पराजिताः। अथ विजितम् आहत्य स्वर्ण पदकत्रयम्। इतः अतिरिच्य मुष्टि क्रीडायामपि अनेके क्रीडकाः बर्मिंघम राष्ट्रमण्डल क्रीडासु पदकानि प्राप्तवन्तः एव। समग्रतया आकल्यते चेत् क्रीडा जगति भारतं साम्प्रतं नवम् अभिनवम् एव कीर्तिमत्वं सृजति। यदि पृष्ठे प्रति क्रीडकपरः वर्षान्तरावधिकः श्रमः तु अस्ति एव, परम् एतेन सह एव अस्ति प्रशासनद्वारा सुलभायितं समुचितं दिङ्निर्देशम् अथ आपेक्षिकम् अधिक सौविध्य प्रापणम् इति। एतत् कथनं तावत् न युक्तं स्यात् यत् अनतिचिरमेव भारतं क्रीडा जगतः शक्तिपुञ्जरूपेण स्यात्। सर्वसम्मुखं यदि क्रीडकाः क्रीडागतं प्रतिपटलम् एव स्वीय भव्य प्रदर्शनेन द्योतयेयुः इति। वार्तावली वृत्तम् डीडी न्यूज़। अहो भव्या भारतीया प्रस्तुतिः। आम्, यथा क्रीडायाम् अस्माकं क्रीडकाः विभिन्न क्रीडासु सूर्योत्कृष्ट प्रदर्शनेन पदकानि विजित्य भारतस्य गौरवं स्थापयन्ति, तथैव संस्कृत मम्मी की छुटकी, डैडी की गुड़िया, पल में जो भर दे खुशियों से दुनिया। खट्टी मीठी बातें, मस्ती मुलाकातें, दिल में बसी सबके इस घर की बेटियां। हर घर के हर दिल में बसा अमूल ताजा, हमेशा फ्रेश। इस घर की बेटियां। अभी तो बजट टाइट है दुबे जी, मैं कोई दूसरा सीमेंट आपको सोचकर बताता हूँ। राजीव, कोई दूसरा सीमेंट आगे चलकर कोई गड़बड़ हो गई तो? डोंट वरी मम्मा, हम फिर से बना लेंगे। अरे ऐसे नहीं होता बेटा, घर थोड़े बार बार बनता है। हाँ दुबे जी, वो सीमेंट सिर्फ अल्ट्राटेक ही लगेगा। हाँ बिल्कुल पक्का। घर एक मौका एक, इसीलिए सीमेंट भी देश का नंबर 1 अल्ट्राटेक। जगति अपि सन्ति अनेके संस्कृत भाषा क्रीडकाः। एतेषु संस्कृत भाषा क्रीडकेषु प्रेरक वक्तृषु विशिष्य बाल साहित्य कर्तृषु अन्यतमः अस्ति अस्माकम् अद्यतनः संवादातिथिः श्रीमान् डॉक्टर संपदानंद मिश्रः। अवलोकयामः तावत् संवादमेनम्। संस्कृत प्रसार कर्म लीनम संस्कृत भाषा प्रवीणम डॉक्टर संपदानंद मिश्रवर्यम अहम सस्वागतम नमस्करोमि। नमस्कार महोदय, वस्तुतः संस्कृत दिनस्य माहात्म्यं यदस्ति तत् सर्वसम्मुखं भवति एव, अतः एतदेव उद्दिश्य एतस्मिन् साक्षात्काराङ्कने संस्कृत भाषायाः वैशिष्ट्यम् आश्रित्य एव सर्वं परिपृच्छते इति मम आग्रह विशेषः अस्ति। तर्हि मम प्रथमः प्रश्नः अस्ति यत् संस्कृत भाषा वैज्ञानिकी भाषा इति प्रायशः सर्वदैव उच्यते, सर्वे शृण्वन्ति,
सर्वे वारं वारं वदन्ति च, परन्तु नवीनैः तथ्यैः भवान् किं प्रतिपादयितुम् अर्हति यत् अश्रुतैः वस्तुतः नाम तथ्यैः यत् एवमस्ति वैज्ञानिकता संस्कृतभाषायाः? अस्तु, सर्वेभ्यः नमो नमः। व्यावहारिकदृष्ट्या यादृशं कार्यम् अहं बालैः सह करोमि, यादृशं किञ्चित् गवेषणं मम वर्तते, तदाधारीकृत्य किञ्चित् मम स्वीयम् अनुभवम् अत्र प्रस्तौमि। अस्तु। बालानाम् आन्तरविकासे यथा मया परिशीलितं, प्रायः ये बालाः अध्ययने असमर्थाः भवन्ति तेषां मस्तिष्केषु समस्या वर्तते। तादृशं करोमि। संस्कृतभाषायाः वर्णमालां पश्यामः चेत् तत्र या वैज्ञानिकता वर्तते तत् कोऽपि अस्वीकर्तुं न शक्नोति। तत्तु वयं सर्वेपि स्वीकुर्मः, तथापि तस्य प्रभावः कीदृशः अस्ति बालेषु तस्मिन् विषये मम स्वकीय अनुभवः वर्तते। अस्माकं ग्रामे एकः आसीत् बालकः, यस्य मस्तिष्केषु एतादृशी मन्दता आसीत्, मन्थरता आसीत्, वक्तुमपि न शक्नोति। किन्तु यदा तस्य उपनयनं जातं, यदा सः 8 वर्षीयः आसीत्, तस्मिन् वयसि यदा उपनयनं जातं, यज्ञोपवीतं यदा धारणं कुर्वन्ति वटवः, तादृशे वयसि, तर्हि तस्मिन् समये ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि इति प्रसिद्धः गायत्री मन्त्रः तस्य कर्णयोः तत्र पाठितः, गुरुपक्षतः दीक्षारूपेण गुरुमुखात् प्रदीयते। तदनन्तरं सः बालः यदा एतस्य पुनः पुनः उच्चारणार्थं सः प्रयत्नं कृतवान्, बहु प्रयासः कृतः तेन। शनैः शनैः अस्माभिः सर्वैः एतत् दृष्टं यत् यः बालः वक्तुं न शक्नोति, यस्य बालस्य व्यवहारे चलने अपि त्रुटयः आसन्, दोषाः आसन्, सः बालः इदानीं स्पष्टतया वक्तुं शक्नोति। यदा अहं स्वयम् अपश्यम् एतत्, तस्मिन् समये मम मनसि अपि विचारः उद्भूतः, यदा संस्कृतभाषायाः संरचनायां मन्त्रेषु, श्लोकेषु, गीतेषु तत्र यत् छन्दः वर्तते, या लयात्मकता वर्तते, एतदेव कारणं यत् अस्माकं मस्तिष्केषु एतस्य साक्षात् प्रभावः अस्ति। एवं पश्यामः चेत् शब्दानां संरचनायां व्युत्पत्तौ यादृशी सचेतनता, जागरूकता अस्माकं ऋषिभिः तत्र विहिता, अद्भुतमेतत्, वास्तविकतया अद्भुतमेतत्। एवं प्रत्येकस्य शब्दस्य व्युत्पत्तिः, प्रत्येकस्य शब्दस्य उद्भवः मानवीय चेतनाम् अधिकृत्य, मानवीय चेतनायाम्, अस्माकं मानव चेतनायां किं किं भवति, अस्माकं मनस्थितिः कीदृशी अस्ति, अस्माकं मनस्सु मस्तिष्केषु किं भवति, अस्माकं चेतनायां किं भवति, कीदृशः अनुभवः भवति, एतत् सर्वम् अवलम्ब्य एव शब्दानां निर्माणं कृतः वर्तते। एषा एव एका वैज्ञानिकता, यस्मिन् विषये अहं बहु अधिकं कार्यं करोमि, यत् संस्कृत अनट्रान्स्लेटेबल इति। किमर्थम् अस्याः भाषायाः साक्षात् अनुवादः, साक्षात् भाषान्तरं कर्तुं न शक्यते। तत्र गभीरः अर्थः वर्तते, यः अर्थः अस्माकं चेतना संलग्नः। सत्यं। वैज्ञानिकता विषये एव मम अग्रिमः प्रश्नः वर्तते महोदय, यत् यापि वैज्ञानिकता भवति वस्तुतः तत्र परिष्कारस्य इतोपि आवश्यकता भवति इति वयं तु विज्ञानदृष्ट्या परिपश्यामः एव, परन्तु संस्कृतसन्दर्भे यदापि चर्चा भवति तदानीम् एवं वयं कथयामः यत् अत्र परिष्कारस्य आवश्यकता नास्ति, तथा परिष्कारस्य आवश्यकता नास्ति, एवं नास्ति यत् सर्वथा नास्ति, एवं तथा न वयं वदामः, तथापि अस्माकं मनस्सु एवमेव भवति विचारः यत् अत्र परिष्कारस्य आवश्यकता नास्ति, यतः वयं पाणिनितः अथवा येपि अन्ये येपि सन्ति विद्वांसः
तेषां दृष्ट्या वयं न बुद्धि तत्र मन्तः तथा स्मः, अत एव तत्र वैज्ञानिकता या अस्ति सुनिश्चिता सा एव तत्र सुनिश्चिता नाम स्थिता स्यात् इति। अत्र परिष्कर्तुं तत्र अवसरः अस्ति वा इत्येव मम साधारणी जिज्ञासा दर्शकानां पक्षतः। यदि सर्वथा वयम् एतत् पुनः चिन्तयामः, भाषायाः परिष्करणं, भाषायाः सरलीकरणं अपि किं भवति, कृत्रिमा अपि भवति। कृत्रिमता न भवेत्, सहजता भवेत्, स्वाभाविकता भवेत्। भाषा मध्ये नवशब्दानाम् अपि प्रवेशः, नवशब्दानां निर्माणः, पुनश्च भाषायाः युगानुगुणं तस्य परिवर्तनम् अपि अपेक्षितं वर्तते। किन्तु तत् पाणिनिसम्मतं भवति, व्याकरणसम्मतं भवेत्, एतत्तु वयं सर्वेपि स्वीकुर्मः। किन्तु परिष्कारस्य आवश्यकता अपि वर्तते। किन्तु तथापि तस्य तादृशी किमुच्यते, किञ्चित् इंटेन्स परिष्करणं, यथा बहु तत्र बहवः चिन्तयन्ति न सर्वथा भाषा शास्त्रीया एव भवेत्, तत्र मम किञ्चित् संकोचः वर्तते। अहं तु सरलां भाषाम् इच्छामि, यां भाषां बालाः साधारणजनाः बुद्धुं शक्ष्यन्ति। तादृशी सहजा सरला भाषा, शुद्धभाषा भवति चेत् तर्हि संस्कृतस्य प्रचारः प्रसारः, संस्कृतस्य स्वीकृतिः जनैः तत्र भवितुम् अर्हति। एतेनैव सम्बद्धः मम प्रश्नः यत् येन केन अपि प्रकारेण संस्कृतश्रियः वर्धनं भवेत्, एतदेव उद्दिश्य वस्तुतः अशुद्ध्यादिकं यत्किमपि भवति आरम्भिकरीत्या अथवा नाम वारं वारमपि यदापि भवति तदानीं नाम भवति यत् अस्तु संस्कृतमेव वर्धते तद्वारा, एवं भवति मतिः बहुनां विदुषाम् अथ संस्कृतप्रयोक्तॄणाम्। परन्तु यदि संस्कृतस्य नाम वस्तुतः यद् संस्कृतं यद् अस्ति नाम एव, तर्हि तद्दिशा नाम सर्वथा तत्र यः अर्थः अस्ति संस्कृतपदस्य तथा एव कर्तुं यदि कश्चित् कथयति तर्हि दुराग्रहः अयं वस्तुतः, एवमपि तत्र आक्षेपः भवति। अतः सरलः एवमस्ति, कठिनः एव अस्ति प्रयोगः, तर्हि द्वयोः मध्ये सामञ्जस्यं यद्भवति, मम प्रश्नः बहुभिः सह एवमेव मया तत्र भवति, मम प्रश्नः भवति, तत्र सामञ्जस्यं वस्तुतः न दृश्यते संस्कृतस्य सम्यक् रूपेण तत्र येन प्रसारः भवेत्। एतस्मिन् नाम तत्र सन्दर्भे किं भवान् विशेषतः वक्तुम् अर्हति यत् एतदर्थं किं कल्पितं स्यात् यत् नाम पक्षद्वयमपि तत्र सन्तुष्टं भवेत्? पश्यतु, केवलं संस्कृतस्य प्रसारबहुलतां मनसि स्थापयित्वा कथमपि संस्कृतम् अग्रे गच्छतु इति एकः विचारः भवति। ये जनाः एतादृशं विचारं स्थापयन्ति तेषामपि स्वकीयं किमपि कारणं तत्र भवति, यथा कथमपि संस्कृतम् अग्रे गच्छतु इति। अस्तु, सम्यक् विचारः। किन्तु संस्कृतं नाम यत् परिष्कृता भाषा, यदर्थम् एतत् संस्कृतम् इति उच्यते, पॉलिश्ड रिफाइन्ड इति उच्यते, तत्र कारणं भवति संस्कृतशब्दस्य शुद्ध उच्चारणे, शुद्ध प्रयोगे यादृशं शुद्ध स्पन्दनं जायते, तदेव शुद्ध स्पन्दनम् अस्माकं चेतनां परिष्करोति। तत्र यदि तादृशी शुद्धता न वर्तते तर्हि तस्मिन् स्पन्दने अपि शुद्धता न भवति, तर्हि अस्माकं चेतना अपि तत्र न परिष्कृता भवति। संस्कृतस्य साक्षात् सम्बन्धः अस्माकं चेतनया सह अस्ति। महोदय, भवदीयवचनैः दर्शकाः अथ वयं वार्तावलीयाः अपि कृतकृत्याः, तावत् सर्वेषां पक्षतः अहं भवन्तं तत्र पुनरपि धन्यवादवचनैः विशेषयामि। नमो नमः। धन्यवादः, नमो नमः सर्वेभ्यः दर्शकेभ्यः। संस्कृतदर्शकेभ्यः सर्वदा एतादृशाः प्रेरकसंवादाः अपेक्ष्यन्ते एव। नूनमेव गवीश
अधुना अग्रे सरामः गीतानुवाद स्पर्धा विजेत्री नामोद्घोषं प्रति। दरो दीवार पर हसरत से इत्येतस्य गीतस्य मौलिकानुवादार्थम् एतत् क्रमिकः विजेता अस्ति डॉक्टर CR नागपाल वर्यः। कोटिशः वर्धापनानि भवते विजेत्रीवर। गीतमेतत् संस्कृत स्वरेण समलंकरोति हजारीबाग वास्तव्यः अंकितः सिन्हाः। द्वारे भीते तृष्णया दृश्यं कुर्मः मोदध्वं देशजनाः वयं तु प्रयाणं कुर्मः। वयमपि सौख्याय शक्ताः स्म गृहे तिष्ठन्तः अस्मानपि पितरो भृतवन्तौ दुःखं मृष्यन्तः कालयानस्य इसदपिते नागच्छां कथयन्तः क्रोडेशानि हीनियतयुः यदि मुखतः प्रवहन्ति शिशुं तान्येव जाने स्व शिशुं तान्येव जाने स्व मनसो रञ्जनस्य कृते शिशुं तान्येव जाने स्व मनसो रञ्जनस्य कृते शिशुं तान्येव जाने स्व। स्वीये भाग्ये जन्मतो यातना विहितेयं तापो निहितोऽयं खेदो निहितः शोको विहितोऽयं कस्य चिन्तासि अथ च कस्मिन् तेजो निहितमिदम् अस्माभिर्यदा बलिदर्यां पदं निहितमिदं दूरे देशस्मरणमागतं बोधनस्य कृते दूरे देशस्मरणमागतं बोधनस्य कृते दूरे देशस्मरणमागतम्। सुमधुरं गीतमेतत्। प्रिय वीक्षकाः, विजेतृ शृङ्खलां यथावत् प्रवर्तयितुं भावलयाद्याश्रित गीत स्पर्धायै सद्यस्तनं गीतम् उपस्थाप्यते अत्र एतत्। गीत गाता हूँ मैं गुनगुनाता हूँ मैंने हंसने का वादा किया था कभी इसलिए अब सदा मुस्कुराता हूँ मैं। गीत गाता हूँ मैं गुनगुनाता हूँ मैंने हंसने का वादा किया था कभी इसलिए अब सदा मुस्कुराता हूँ मैं इसलिए अब सदा मुस्कुराता हूँ मैं। प्रदर्शितस्य एतस्य गीतस्य संस्कृतानुवादः एतन्मासिकमेव